श्री गायत्री अष्टकम्। विश्वामित्रतपः फलां प्रियतरां विप्रालिसंसेवितां नित्यविवेकदां स्मितमुखीं कण्डेन्दुभूषोज्ज्वलां ताम्बूलारुणभासमानवदनां मार्ताण्डमध्यस्थितां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननाम्। जाति पङ्कजकेतकी कुवलयै सम्पूजिताङ्घ्रिद्वयां तत्त्वातात्मिकवर्णपङ्क्तिसहितां तत्त्वार्थबुद्धिप्रदां प्राणायामपरायणैर्बुधजनैः संसेव्यमानां शिवां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननाम्। मञ्जीरध्वनिभिः समस्तजगतां मञ्जोद्वसंवर्धनीं विप्रप्रेङ्गितवारिवारितमहा रक्षोगणां मृण्मयीं जप्तुः पापहरां जपासुमणिभां हंसेन संशोभितां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननाम्। काञ्चीचेलविभूषितां शिवमयीं मालार्धमालादिकान् बिभ्राणां परमेश्वरीं शरणदां मोहान्धबुद्धिच्छिदां भूरादित्रिपुरां त्रिलोकजननी मध्यात्मशाखानुतां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननाम्। ध्यातुर्गर्भकृशानुतापहरणां सामात्मिकां सामगां सायङ्कालसुसेवितां स्वरमयीं दूर्वादलश्यामलां मातुर्दास्य विलोचनैकमतिमत् केटीन्द्रसम्राजितां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननाम्। सन्ध्यारागविचित्रवस्त्रविलसत् विप्रोतमैः सेवितां ताराहारसुमालिकां सुविलसत् रत्नेन्दुकुम्भान्तरां राकाचन्द्रमुखीं रमापतिनुतां शङ्कादिभास्वत्करां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननाम्। वेणीभूषितमालकध्वनिकरैर्भृङ्गैः सदा शोभितां तत्त्वज्ञानरसायनज्ञरसना सौदभ्रमद्भ्रामरीं नासालङ्कृतमौक्तिकेन्दुकिरणैः सायन्तमश्चेदिनीं गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननाम्। पादाब्जान्तररेणुकुङ्कुमलसत् पालद्युरामावृतां रम्भानाट्यविलोकनैकरसिकां वेदान्तबुद्धिप्रदां वीणावेणुमृदङ्गकाहलरवान् देवैर्कृतां शृण्वतीं गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननाम्। हत्यापानसुवर्णतस्करमहा गुर्वङ्गणासङ्गमान् दोषान् चैलसमान् पुरन्दरसमा सञ्चिद्य सूर्योपमाः गायत्रीं श्रुतिमातुरेकमनसा सन्ध्यासु ये भूसुरा जप्त्वा यान्ति परां गतिं मनुमिमं देव्याः परं वैदिकाः। इति श्री गायत्री अष्टकं सम्पूर्णम्।